everyone. Today we're gonna sing Krishnashtakam. So let's start. Om Vasudevasutam Devam Kamsachanuramardanam Devaki Paramanandam Krishnam Vande Jagadgurum Atasi Puspashankasham Karnupurna Subhashitam Ratnakankanakeyuram Krishnam Vande Jagadgurum कुटिलालकसंयुक्तं पूर्णचन्द्रनिभासनां विलासत्कुण्डलीधरं कृष्णं वन्दे जगद्गुरुं मन्दारगन्धसंयुक्तं चारुहासां चतुर्भुजं बर्हिपिञ्चावगचूडाङ्गं कृष्णं वन्दे जगद्गुरुम् उत्तुल्लपद्मपत्राक्षां नीलजीमूतपसन्निभं यादवानां शिरोनर्तं कृष्णं वन्दे जगद्गुरुं रुक्मिणीकेलिसंयुक्तं पीताम्बरसुभूषिताम् अवाप्ततुलसीगन्धं कृष्णं वन्दे जगद्गुरुम् गोपिकानां कुचद्वन्दं कुङ्कुमाङ्कितवक्षसं श्रीनिकेतं महेश्वासं कृष्णं वन्दे जगद्गुरुं श्रीवत्साङ्कं मनोरस्कं वनमाला विराजितं विलासत्कुण्डलीधरं कृष्णं वन्दे जगद्गुरुं कृष्णाष्टकमिदं पुण्यं पातरुत्थाय यः पठेत् कोटिजन्मं कृतं पापं स्मरणेन विनश्यति. Thank you for watching.